दक्षिणामूर्तिस्तव उपासकानां यदुपासनीय मुपातवांसं वटशाखिमूले दाक्षिण्यजुषास्वमूर्त्या जागर्तु चित्ते मम बोधरूपम् अद्राक्षमक्षीण दयानिधान माचार्यमाद्यं वटमूलभागे मौनेन मन्दस्मितभूषितेन महर्षिलोकस्य तमोनुदन्तं विद्राविताशेषतमोगणेन मुद्राविशेषेण मुहुर्मुनीनां निरस्य मायां दयया विदत्ते देवो महांस्तत्त्वमसीति बोधम् अपारकारुण्यसुधातरङ्गो रपाङ्गपातैरवलोकयन्तं कठोरसंसारनिधागतप्तान् मुनीनहं नौमि गुरुं गुरूणां ममाद्य देवो वटमूलवासी कृपाविशेषात् कृतसन्निधानः ओङ्काररूपामुपदिश्य विद्या मा विद्यखद्वान्तमुपाकरोतु कलाभिरिन्दोरिव कल्पिताङ्गं मुक्ताकलापैरिव बद्धमूर्तिम् आलोकयो देशिकमप्रमय मनाद्य विद्यातिमिरप्रभातं स्वदक्षजानुस्थितवामपादं पादोदरालाङ्कृतयोगपट्टम् अपस्मृतेराहितपादमङ्गे प्रणौमि देवं प्रणिधानवन्तं तत्त्वार्थमन्ते वसतां ऋषीणां युवापिह सन्नुपदेष्टुमीष्टे प्रणौमि तं प्राक्ततनुर्पुण्यजालौ राचार्यमाश्चर्यगुणादिवासम् एकेन मुद्रां परशुं करेण चान्येन मृगं ददानः स्वजानुविन्यस्तकरपुरस्तादाचार्यचूडामणिराविरस्तु आलेपवन्तं मदनाङ्गभूत्या शार्दूलकृत्या परिधानवन्तम् आलोकये कञ्चन देशिकेन्द्र मज्ञानवाराकरवाडवाग्निं चारुस्थितं सोमकलावतंसं वीणाधरं त्यक्तजटाकलापाम् उपासते केचन योगिनस्त्वमुपात्तनादानुभवप्रमोदम् उपासते यं मुनयः शुकाद्या निराशिषो निर्ममतादिवासाः तं दक्षिणामूर्तितनुं महेश मुपास्महे मोह महार्तिशान्ते कान्त्या निन्दितकुन्दकन्दल वपुण्यग्रोधमूले वसन् कारुण्यामृतवारिभिर्मुनिजनं सम्भावयन्वीक्षितैः मोहध्वान्तविभेदनं विरचयन् बोधेन तत्तादृशा देवस्तत्त्वमसीति बोधयितुं मा मुद्रावतापानिना अघोरनेत्रैरलटानेत्रे प्रशान्तवेषैरभुजङ्गभूषैः अबोधमुद्रैरनपास्तनिद्रैरपूरकामैरमलैरलं नः देवतानि कति सन्ति चावनौ नैव तानि मनसो मतानि मे दीक्षितं जडदयामनुग्रहे दक्षिणाभिमुखमेव दैवतं मुदिताय मुग्धशशिनावतंसिने वसितावले रमणीयमूर्तये जगदीन्द्रजालरचना पठीयसे महसे नमोऽस्तु वटमूलवासिने व्यालम्बिनीभिः परितो जटाभिः कलावशेषेण कलाधरेण पश्यल्ललाटेन मुखेन्दुना च प्रकाशसे चेतसि निर्मलानाम् उपासकानां त्वमुमा सहायः पुण्येन्दुभावं प्रकटीकरोसि यदद्यते दर्शनमात्रतो मे द्रवत्यहो मानसचन्द्रकान्तः यस्ते प्रसन्नामनुसन्दधानो मूर्तिं मुदा मुक्तशशाङ्कमौलेः ऐश्वर्यमायुर्लभते च विद्या मन्ते च वेदान्तमहारहास्यम्।